सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते श्रीगौरी अष्टोत्तरशतनामावळी ॐ गौर्यै नमः ॐ गणेशजनन्यै नमः ॐ गिरिराजतनुद्भवायै नमः ॐ गुहाम्बिकायै नमः ॐ जगन्मात्र्यै नमः ॐ गङ्गाधरकुटुम्बिन्यै नमः ओं वीरभद्रप्रसुवे नम ओं ओम नम ओं विश्व्य नम ओं अष्टमूर्त्यात्मका कष्टरिद्रशम नम ओं शिवाय नम ओं शांव्यय नम ओं शांक नम ओं बालाय नम ओं भवाई नम ओं भद्रदाय नम ओं मंगलदायिन्ई नम ॐ सर्वमङ्गलायै नमः ॐ मञ्जुभाषिण्यै नमः ॐ महेश्वर्यै नमः ॐ महाकामायै नमः ॐ मन्त्राराध्यायै नमः ॐ महाबलायै नमः ॐ हेमाद्रिजायै नमः ॐ हेमवत्यै नमः ॐ पार्वत्यै नमः ॐ पापनाशिन्यै नमः ॐ नारायणांशजाय नमः ॐ नित्या नमः, ओम निरीशा येि नमः, ओम निर्मला येि नमः, ओम अंबिका येि नमः, ओम रुद्राणि येि नमः, ओम मुनिसम सेवया येि नमः, ओम मानिनि येि नमः, ओम मीना कात्मजा येि नमः, ओम कुर्मा येि नमः, ओम कन्यका नमः, ओम दुर्गा नमः, ओम कलिदोषनिशुदिन नमः ॐ कात्यायिन्यै नमः ॐ कृपापूर्णायै नमः ॐ कल्याण्यै नमः ॐ कमलार्चितायै नमः ॐ सत्यै नमः ॐ सर्वमयै नमः ॐ सौभाग्यदायै नमः ॐ सरस्वत्यै नमः ॐ अमलायै नमः ॐ अमरसंसेव्यायै नमः ॐ अन्नपूर्णायै नमः ॐ अमृतेश्वर्यै नमः ओं नमः ओम नम खसच्चिसुधाराई नम ओं बाल्यारादित्यूतेशाई नम ओं भानुकोटिसमुदताय नम ओं हिरण्य नम ओं पराय नम ओं ओम नम ओं नमः नम ओं हरिद्राकुंकुमाराद्याय नम ॐ सर्वकालसुमङ्गल्यै नमः ॐ सर्वभोगप्रदायै नमः ॐ सामशिखायै नमः ॐ वेदान्तलक्षणायै नमः ॐ कर्मब्रह्ममयै नमः ॐ कामकलनायै नमः ॐ काङ्क्षितार्थदायै नमः ॐ चन्द्रार्कायितताटङ्कायै नमः ॐ चिदम्बरशरीरिण्यै नमः ॐ श्री नमः ॐ देव्यै नमः ॐ कामेश्वरपत्न्यै नमः ॐ कमलायै नमः ॐ आरारातिप्रिया नमः ॐ मार्काण्डेयवरप्रदायै नमः ॐ पुत्रपौत्रवरप्रदायै नमः ॐ पुण्याय नमः ॐ पुरुषार्थप्रदायिन्यै नमः ॐ सत्यधर्मरतायै नमः ॐ सर्वसाक्षिण्यै नमः ॐ शशाङ्करूपिण्यै नमः ॐ श्यामलायै नमः ॐ बगलायै नमः ॐ चण्डायै नमः ॐ मातृकायै नमः ॐ भगमालिन्यै नमः ॐ शूलिन्यै नमः ॐ विरजायै नमः ॐ स्वाहायै नमः ओं स्वधाई नम ओं प्रत्यंगिरांकाय नम ओं आर्याय नम ओं दाक्षाण्य नम ॐ दीक्षायै नमः ॐ सर्ववस्तुत्तमोत्तमायै नमः ॐ शिवाभिधान्यायै नमः ॐ वि ॐ श्रीविद्यायै नमः ॐ प्रणवार्थस्वरूपिण्यै नमः ॐ हृङ्कार्यै नमः ॐ नादरूपिण्यै नमः ॐ त्रिपुरायै नमः ॐ त्रिगुणायै नमः ॐ ईश्वर्यै नमः ॐ सुन्दर्यै नमः ॐ स्वर्णगौर्यै नमः ॐ षोडशाक्षरदेवतायै नमः श्रीगौरी अष्टोत्तरशतनामावलिसमाप्तम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसात्विके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते नारायणी नमोस्तु